नमामीशमीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाश आकाशवासं भजेऽहं निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोतितमीशं गिरीशं करालं महाकालकालं कृपालं गुणकारसंसारं पारं नतोऽहं तुषाराद्रिसङ्काश गौरं गम्भीरं मनोभूतकोटिप्रभाषि शरीरं स्फुरन्मौलिकल्लोलिनि चारुगङ्गा लसद्बाल बालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं भूसुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीं पतिभावगम्यं कलातीतकल्याणकल्पान्तकारी सदा सच्चिदानन्ददाता पुरारी चिदानन्दसन्दोहमोहापहारी प्रसीद प्रसीद प्रभो मन्मधारी नयावधुमानाथ पादारविन्दं भजन्ति ह लोके परे वनाराणं न तावत् सुखं शान्तिसन्तापनाशं प्रसीद प्रभो सर्वभूतादिवासं न जानामि योगं जपं नैव पूजां नतोऽहं सर्वदा शम्भुमतुभ्यं जराजन्मदुःखोद्धतातप्यमानो प्रभो पाहि आपन्नमामीश शम्भो। रुद्राष्टकम् इन्दं प्रोतं विप्रेण हर्तोषये ये पठन्ति नरा भक्त्या तेषां शम्भु प्रसीदते। ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय। हर हर महादेव। आप सभी के प्रतीक्षा नैयर की तरफ से महाशिवरात्रि पर्व की घणी घणी शुभकामना। हर हर महादेव।